भद्रं करुणे विश्वणुयाम देवाः भद्रं पश्ये माक्षवीर्यजत्राः स्थिरैरङ्गैः सृष्टुवादुंसस्तनूभिः वशेम देवहितन्यदायुः स्वस्ति नो इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नोस्ताक्षो हरिश्च नेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिद्विदं ब्रह्मासि त्वं साक्षाद्वां त्वासि नित्यं ऋतं वश्मि सत्यं वश्मि अवत्वं मां अवभक्तारं अवश्रोतारं अवधातारं अवधातारं अवानुच्चारणमवशिष्यम् अवपश्चात्ताते अवं पुरस्ताते अवोत्तरात्ताते अवदक्षिणाताते अवचोर्धातात् अवधराताते सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयश्चन्तं मयः त्वमानन्दममश्चं ब्रह्ममयः त्वं सच्चिदानन्दादिति योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्तो जायते सर्वं जगदितं तत्तो सृष्टति स्वर्वं जगदितं त्वयि लयमेष्यति सर्वं जगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्तारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायस्त्वं सूर्यस्त्वं चन्द्रमास्त्रं ब्रह्म भूर्भुवस्सुवरो गणादिये पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वार्यस्परतरः अर्धेन्तुलसितं तारेण रुद्धम् एतत्त्ववमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसान्धानं सकुम्भिता शिन्दिः शैषा गणेशविद्या गणकऋषिः निच्छ्रिद्दायत्री छन्दः गणपतिर्देवता ॐ गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणम् रदं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णाकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः
नमो भ्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते हस्तुलंबोदराय कदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षेण्योधीते स्वं ब्रह्मा भूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापाः प्रमुच्यते शायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जायनो पापो पापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्यायन देयं यो अधिमोहादास्यते स पापीयान् भवते सहस्रवर्तनात्ययन काममधीते त्वं तमनेन साधयेत अनेन गणपतिमविषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्चन्य जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान विवेति कताच नेति यो दुर्वाङ्कुरैर्यजति स वै श्रवणो भमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रैण यजति स वाञ्छितफलमवाप्नोति यस्याज समिद्भर यजते स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणां सम्यग्ग्राह्या सूर्यवर्चस्वी भवति सूर्यगृहे महानन्दां प्रतिभास्य निधो वजपत्वा सिद्धमन्त्रो भवति महाविघ्नाया प्रमुच्यते महादोषाः प्रमुच्यते महाप्रत्यवायाः प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद्या इत्युपनिषद भद्रं करुणे विष्णु यामदेवाः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैः सृष्टुवादुंसस्तनूभिः वशेम देवहितन्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न स्पूषा विश्ववेदाः स्वस्ति नोक्षाक्षो हरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः।